चतुर्थस्कन्धः अथ द्वादशोऽध्यायः 12th chapter from श्लोका 1 मैत्रेय उवाच ध्रुवं निवृत्तं प्रतिबुध्य वैशसात् अपेतमन्युं भगवान् धनेश्वरः तत्रागतश्चारणयक्ष किन्नरैः संस्तूयमानोऽभ्यवदत् कृताञ्जलिम् गणद उवाच भो भो क्षत्रियदायाद् परितुष्टोऽस्मि तेन यस्त्वं पितामहादेशात् वैरं दुत्यजमत्यजः न भवान् अवधीत्यक्षात् न यक्षा भ्रातरं तव काल एव हि भूतानां प्रभुरप्ययभावयोः अहं त्वमित्यपार्थादीः अज्ञानात् पुरुषस्य हि स्वाप्नीवा भात्य तद्ध्यानात् यया बन्धविपर्ययौ तद्गच्छद्रुवभद्रन्ते भगवन्तं मधोक्षजम् सर्वभूतात्मभावेन सर्वभूतात्मविग्रहम् भजस्व भजनीयाङ्घ्रि अभवाय भवच्छिदम्
युक्तं विरहितं शक्त्या गुणमय्यात्ममायया प्रणेहि कामं नृपयन् मनोगतम् मत्तस्त्वमौतानपदे विशङ्कितः वरं वरार्हुं जनाभपादयोः अनन्तरं त्वामयमङ्गशुश्रुव मैत्रेय उवाच राजराजेन वराय चोदितः भृगो महाभागवतो महामतिः आरौ तव व्रेचलितां स्मृतिं यया करत्ययत्नेन दुरत्ययं तमः तस्य प्रीतेन मनसा तां दत्त्वा ऐडविडस्ततः पश्यतः अन्तर्दधे सोऽपि स्वपुरं प्रत्यपद्यत अथाय दत्त यज्ञेशम् क्रतुभिः भूरि दक्षिणैः द्रव्यक्रिया देवतानां कर्मफलप्रदम् सर्वात्मनि अच्युते सर्वे तीव्रौघा भक्तिमुद्वहन् तदर्शात्मनि भूतेषु तमेवावस्थितं विभुम् तमेवं शीलसम्पन्नं ब्रह्म
ब्रह्मण्यं दीनवत्सलं गोप्तारं धर्मसेतूनां मेनिरे पितरं प्रजाः सत्रिंशद्वर्षसाहस्रम् दशासक्षितिमण्डलम् भोगैः पुण्यक्षयं कुर्वन् अभोगैरशुभक्षयम् एवं बहुसवं कालम् महात्मा विचलेन्द्रियः त्रिवर्गौ पैकं नीत्वा पुत्रायादानृपासनम् मन्यमान इदं विश्वम् माया रचतिमात्मने अविद्या रचित स्वप्न गन्धर्वनगरूपमम् आत्मस्त्री अपत्य सुहृदो बलमृद्धकोशम् अंतःपुरं परिविहार भुवश्चरण्याः भूमण्डलं जलधिमेखलयमाकलय्य कालोपसृष्टमिति स प्रययो विशाला तस्यां विशुद्धकरण शिववार्दिगाह्य मध्वासनं जितमरुन् मनसा हृताक्षः मूले दधार भगवत् प्रतिरूपये तत् ध्यायन्तरव्यवहितो व्यसृजत् समाधौ
भगवति प्रवहन्मजस्त्रम् आनन्दबाष्पकलया मुहुरध्यमानः विक्लिध्यमान हृदयः पुलकाचिताङ्गः न आत्मानमस्मरदसौ इति मुक्तलिङ्गः तददर्श विमानाग्र्यम् नभसोऽवतरद्ध्रुवः विभ्राजयद्दश दिशो राकापतिनिबोधितम् तत्रानुदेव प्रवरौ चतुर्भुजौ श्यामो किशोरौ अरुणाम्बुजक्षणौ स्थितौ अवष्टभ्य गदां सुवाससौ किरीटहाराङ्गदचारुकुण्डलौ विज्ञायतौ उत्तमगायकिङ्करौ अभ्युत्थितः साध्वसविस्मृतक्रमः नामानि गृह्णन् मधुद्विषः पार्षद्प्रदानौ इति संहताञ्जलिः तं कृष्णपादाभिनिविष्टचेतसं बद्धाञ्जलिं प्रश्रयनं प्रकण्ठरम् सुनन्दनन्दौ उपसृत्य सस्मितम् प्रत्यूचतुः पुष्करनाभसम्मतौ नन्दनन्दावूचतुः भो भो
सुभद्रं ते वाचन्नो वहितः शृणु यः पञ्चवर्षः तपसा भवान् देवमति त्रिपत् तस्याखिल जगद्धातुः आवां देवस्य शान्तिनः पार्षदाविह सम्प्राप्तौ नेतुं त्वा भगवत्पदम् सुदुर्जयं विष्णुपदं चितं त्वया यत्पूरयो प्राप्य विचक्षते परम् आतिष्ठ तच्छन्द्रदिवाकरादयो आतिष्ठ तच्छन्द्रदिवाकरादयो रक्षतारा पर्यन्ति दक्षिणम् अनास्तितं ते पितृभिर्लन्यैः अनास्तितं ते पितृभिः अन्यैरप्यङ्गकर्हिचित् आतिष्ठ जगतां वन्द्यम् तद्विष्णोः परमं पदम् एतद्विमानप्रवरम् उत्तमश्लोकमौलिना उपस्थापितमायुष्मन् अधिरोढुं त्वमर्हसि उत्तम